ஸ்ரீமன் நாராயணியம் தசகம் 98 நிஷ்கல பிரம்ம உபாசனம், முழுமையான பிரம்மத்தின் வழிபாடு. நமஸ்கார தசகம். ஸ்ரீ ஹரியே நமக. கோபிகா ஜீவனஸ்மரணம். கோவிந்த கோவிந்தா. யஸ்மின்னேதத் விபாதம் யத இதம் அபவத் ஏன சேதம் யயேதத் யோஸ்மாதுத்தேன ரூப கலு சகலமிதம் பாசிதம் யஸ்ய பாசா யோ வாசாம் தூர தூரே புனரபி மனசாம் யஸ்ய தேவா முனீந்திர नो विद्युस्तत्त्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते। जन्मातु कर्म नाम स्फुटमिह गुणदोषादिकं वा न यस्मिन् लोकानामूतये यस्वयमनुभजते तानि मायानुसारी बिभ्रच्छक्तिररूपोऽपि च बहुतररूपो भात्यद्भुतात्मा तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते। नो तिर्यञ्चन्न मर्त्यं न च सुरमसुरं न स्त्रियं नो पुमांसं न द्रव्यं कर्म जातिं गुणमपि सदसद्वापि ते रूपमाहुः। शिष्टं यस्यान्निषेधे सति निगमशतैर्लक्षणावृत्तितस्तत् कृच्छ्रेणावेद्यमानं परमसुखमयं भाति तस्मै नमस्ते। मायायां बिम्बितस्त्वं सृजसि महदहङ्कार तन्मात्र भेदैः भूतग्रामेन्द्रियाद्यैरपि सकल जगत्स्वप्न सङ्कल्पकल्पं भूयः संहृत्य सर्वं कमट इव पदान्यात्मना कालशक्त्या गम्भीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते। शब्द ब्रह्मेति कर्मेत्यनुरिति भगवन् काल इत्यालपन्ति त्वामेकं विश्वहेतुं सकलमयतया सर्वथा कल्प्यमानं वेदान्तैर्यत्तु गीतं पुरुषपरचिदात्माभिदं तत्तु तत्त्वं प्रेक्षामात्रेण मूलप्रकृतिविकृतिकृत् कृष्ण तस्मै नमस्ते। सत्त्वेन सत्तया वा न च खलु सदसत्त्वेन निर्वाच्य रूपा दत्ते या सावविद्या गुणपणिमतिवत् विश्वदृश्यावभासं विद्या त्वं सैव याता श्रुतिवचनलवै यत्कृपास्यन्द लाभे संसारारण्य सद्यस्त्रुटन परशुतां येति तस्मै नमस्ते। भूषासु स्वर्णवद्वा जगति घटशरावादिके मृत्तिकावत् तत्त्वे सञ्चिन्त्यमाने स्फुरति तदधुनाप्यद्वितीयं वपुस्ते। स्वप्नद्रष्टु प्रबोधेति मिरलय विदौ जीर्णरज्जोष यद्वत् विद्यालाभे तथैव स्फुटमपि विकसेत् कृष्ण तस्मै नमस्ते। यद्भीत्योदेति सूर्यो दहति च दहनो वाति वायुस्ततान्ये यद्भीता पद्मजाद्या पुनरुचित बलीना करन्तेऽनुकालम् येनैवारोपिता प्राङ्निजपदमपि ते च्यावितारश्च पश्चात् तस्मै विश्वं नियन्त्रे वयमपि भवति कृष्ण कुर्मः प्रणामम्। त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्र्यक्षरस्यैकवाच्यं त्रीशाणामैक्यरूपं त्रिभिरपि निगमैर्गीयमानस्वरूपं तिस्रोऽवस्थाविदन्तं त्रियुगजनिजुषं त्रिक्रमाक्रान्तविश्वं त्रैकाल्ये भेदहीनं त्रिभिरहमनिशं योगभेदै भजे त्वां। सत्यं शुद्धं विबुद्धं जयति तव वपुर्नित्यमुक्तं निरीकं निर्द्वन्द्वं निर्विकारं निखिलगुणगणव्यञ्जनाधारभूतं निर्मूलं निर्मलं तन्निरवधिमहिमोल्लासि निर्लीनमन्तक निस्सङ्गानां मुनीनां निरुपम परमानन्दसान्द्रप्रकाशं दुर्वारं द्वादशारं त्रिशतपरिमिलषष्टि पर्वाभिवीतं सम्भ्राम्यत्क्रूरवेगं क्षणमनुजगदाचिद्य सन्धावमानं चक्रन्ते कालरूपं व्यतयतु नतु मां त्वत्पदैकावलम्बं विष्णो कारुण्य सिन्धो पवनपुरपति पाहि सर्वामयौगात्। श्रीहरये नमः। गोपिका जीवनस्मरणं। गोविन्द गोविन्द।